उच्छिष्टगणपतिस्तोत्रं देव्युवाचा नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पासवराभयानि श्रुणिं च हस्तं गणपं त्रिनेत्रं स चामरस्त्रीयुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनादकल्पं रूपं मनोज्ञं शरणं प्रपत्ये वेदान्तवेद्यं देवादिवं यं सुकृतैकगम्यं तम्बेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवक्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्यचन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विशानं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोवतान्नः पितुर्जटाजूटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः समहिध्रपुत्र्या निवारितः पातु सदा गजास्यः अम्बोदरो देवकुमारसङ्गै क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यनननर्तरं यं भयता सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्रा सुकरेण तच्छा उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां दुगुञ्जत् प्रमरावलिं वै तं श्रोत्रतालैरपसारयं तं स्मरेद्गजास्यं गजास्यां हृत्स्नरोजे वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुख रमास्यं गुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भम् कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत्स्वचित्ते सकलेष्टदं तं सभीष्म जलं समादाय कुचौ प्रक्षालया मासषडास्य पीतौ स्पार्धं मुदेसौ कलभानोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारनतो धरित्र्यां नियमादिकानां लोकैकवन्द्यं का प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा संभोगलोलं मदविह्वलाङ्गं विघ्नौ गविद्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्बभुध्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनिन् सुरान् भक्तजनांश्च सर्वान् सपातु रत्यास्तु सदा गजास्यः द्वैपायनोक्तानि स निश्चयेन स्वदन्तकोट्यानिखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपो मनसा स्मरामि क्रीडातटान्ते जलदा विभास्येवेलाजले लम्बपतिः विचिन्त्य कस्येति सुरास्तदा तं विश्वेश्वरं वाग्भिरभिष्टवन्ति वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मदधत्सुतीनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थानो परं रूपमसौ सपायात् इमां स्तुतिं यः पठतिह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरयानि तां तं दारिद्र्यसङ्गं सविदारये नः इति श्रीरुद्रयामलतन्त्रे हरगौरीसंवादे उच्छिष्टगणेशस्तोत्रं समाप्तम्